ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో గరుడ కవచ స్తోత్రం. ఓం అస్య శ్రీ గరుడ కవచ స్తోత్ర మంత్రస్య నారద ఋషిః వైనతేయో దేవత అనుష్ఠుప్ ఛందః మమ గరుడ ప్రసాద సిద్ధ్యర్థే జపే వినియోగః. शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णा पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्ता खगेश्वरः पातु कराग्रे तरुणाकृतिः नखायुधः पातु कक्षौ मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्वदा नाभिं पातु महातेजाः कटिं पातु सुधाकरः ऊरू पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फौ विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्ष्यः पादाङ्गुली तथा रोमकूपानि मे वीरः त्वचं पातु भयापहः इत्येवं दिव्यकवचं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम् इति श्रीनारदगरुडसंवादे श्रीगरुडकवचं सम्पूर्णम्. ॐ श्रीगरुडाय नमः. ॐ शान्ति शान्ति शान्तिः. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ లైక్, షేర్, కామెంట్. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.